ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ರೀ ಗಣೇಶಾಯ ನಮಃ. ಶ್ರೀಮಾತ್ರೇ ನಮಃ. ಓಂ ಈತಿ ಬಾಧಾ ವಿನಾಶಿನ್ಯೈ ನಮಃ. ஸ்ரீமத்தேவி பாகவத மகாபுராண மூல பாராயணம் ஸ்கந்தம் 6 அத்தியாயம் 5 ஸ்ரீதேவி ஸ்தோத்திரம். ஓம் நமச்சண்டிகாயை வியாசோவாச்ச ததா சிந்தாதுரான் வீக்ஷ்ய சர்வான் சர்வார்த்த தத்வவித் பிராஹ பிரேம பரோத் भ्रान्तान् माधवो मेदिनीपते विष्णुर्वाच किं मौनमाश्रिता योऽयं प्रवन्तु कारणं सुराः सदसत्त्वापि यच्छ्रुत्वा यतिष्येतान् निवारणे देवावोचुः किमज्ञातं तव विभो त्रिषु लोकेषु वर्तते सर्वं वेद भवान् कार्यं किं पृच्छसि पुनः पुनः त्वया पूर्वं बलिर्भक्तः चक्रो देवादिपकृतः वामनं वपुरास्ताय क्रान्तं त्रिभुवनं पदैः. अमृतं त्वाहृतं विष्णो दैत्याश्च विनिपातिनाः त्वं प्रभु सर्वदेवानां सर्वापद्विनिवारणे विष्णुर्वाच न भेतव्यं सुरवरा वेद्मयुपायं सुसम्मतं तद्वदाय प्रवक्ष्यामि येन सौख्यं भविष्यति अवश्यं करणीयं मे भवतां हितमात्मना बुद्ध्या फलेन चार्थेन येन केनच्छलेन वा उपाया खलु चत्वारः कथिताः तत्त्वदर्शिभिः सामादय सुहृत् स्वेव दुर्हृष्टेषु विशेषतः ब्राह्मणास्य वरो दत्तः तपसाराधितेन च दुर्जयत्वं च सम्प्राप्तं वर दुस्साध्योऽसौ सुरा शत्रुः विनाशामप्रतारणं प्रलोप्य वशमानेयो हन्तव्यस्तु ततः परं गच्छत्वं सर्वगन्धर्वा यत्रास्ति बलवत्तरः सामतस्य प्रयुञ्जत्वं तत्येनं विजेष्यत संगम्य शपथान् कृत्वा विश्वास्य समयेन हि मित्रत्वं च समादाय हन्तव्यप्रबलो रिपुः अदृश्य सम्प्रवेक्ष्यामि वज्रमस्य वरायुधं साहाय्यं च करिष्यामि शक्रयाहं सुरोत्तमाः समयं च प्रतीक्षत्वं सर्वतैवायुषक्षये मरणं विपुतास्तस्य नान्यता सम्भविष्यति गच्छत्वं ऋषिभिः सार्धं गन्धर्वा कपटावृत यथा स याति विश्वासं तथा कार्यं प्रतारणं गुप्तोऽहं सम्प्रवेक्ष्यामि भविं सञ्चादितं दृढं विश्वस्तं मघवा शत्रुं हनिष्यति न चान्यथा विश्वासस्य कृते पापं कृत्वा शक्रस्तु पृष्ठतः मत्सहायोत वज्रेण जातयिष्यति पापिनं न दोषोऽत्र षटे शत्रौ षाढ्यमेव प्रकुर्वतः नान्यथा बलवान् वद्यः शूरधर्मेण जायते वामनं रूपमादाय मयायं वञ्चिता बलिः कृत्वा च मोहिनी वेषं दैत्या सर्वेऽपि वञ्चिताः भवन्तः सहिताः सर्वे देवीं भगवतीं शिवां गच्छत्वं शरणं भावैः स्तोत्रमन्त्रैः सुरोत्तमाः साः वन्दामहे सदा देवीं सात्विकीं प्रकृतिं परां सिद्धितां कामदां कामां दुरापापकृतात्मभिः इन्द्रोऽपि तां समाराध्य हनिष्यति रिपुं रणे मोहिनी सा महामाया मोहयिष्यति दानवं मोहितो मायया वृत्रः सुखसाध्यो भविष्यति प्रसन्नायां पाराम्बायां सर्वं साध्यं भविष्यति नो चेन्मनोरथावाप्तिः न कस्यापि भविष्यति अन्तर्यामि स्वरूपा सा सर्वकारणकारणा तस्मात् तां विश्वजननीं प्रकृतिं परमादृताः भजत्वं सात्विकै भावैः शत्रुनाशाय सत्तमाः पुरा मयापि सङ्ग्रामं कृत्वा परमदारुणं पञ्चवर्षसहस्र विप्रलब्धौ महाबाहो दानवो मदगर्वितौ तथा कुरु त्वं प्रकृतेः भजनं भावसंयुताः सर्वथा कार्यसिद्धिं सा करिष्यति सुरोत्तमाः एवं ते दत्तमतयो विष्णुना प्रभविष्णुना जग्मुस्तु मेरुशेखरं मन्दारद्रुमद्मण्डितम् एकान्ते संस्थिता देवाः कृत्वा ध्यानं जपं तपः तुष्टुर्जगतां दात्रीं सृष्टिसंहारकारिणीं भक्तकामदुःखामम्बां संसारक्लेशनाशिनीं देवा
वोचुः देवी प्रसीद परिपाहिसुरान् प्रतप्तान् वृद्रासुरेण समरे परिपीडितां च दीनार्तिनाशनपरे परमार्थतत्त्वे प्राप्तां स्वदङ्घ्रिकमलं शरणं सदैव त्वं सर्वविश्वजननी परिपालयास्मान् पुत्राणि वाति पतितान् रिपुसङ्कटेऽस्मिन् मातर्नतेऽस्त्य विदितं भुवनत्रयेऽपि कस्मादुपेक्षसि सुरानसुरप्रतप्तान् त्रैलोक्यमेतदखिलं विहितं त्वयैव ब्रह्मा हरिपशुपते तव वासनोत्ताः कुर्वन्ति कार्यमखिलं स्ववशान ते ब्रूषपङ्कचालन वशाद्विहरन्ति कामं माता सुतान् परिभवात् परिपाति दीनान् ऋतिस्त्वयैव रचिता प्रकटापराधान् कस्मान्न पालयसि देवि विनापराधाः अस्मां स्वतङ्घ्रि शरणान् करुणारसाब्धे नूनं मदङ्घ्रिभजना पदाखिलैते भक्तिं विहाय विभवे सुखभोगलुप्ताः नेमे कटाक्षविषया इति चेन्न सैषा रीतिसुते जनकर्तरि चापि दृष्टा दोषो नोऽत्र जननी प्रतिपादि चित्ते यत्ते विहाय भजनं विभवे निमग्नाः मोहस्त्वया विरचितप्रभवत् यसौ न तस्मात् स्वभावकरुणे तयसे कथं न पूर्वं त्वया जननि दैत्यपतिबलिष्ठो व्यापादितो महिषरूपधर किलाजौ अस्मत्कृते सकललोकभयावहोऽसौ वृत्रं कथं न भयतं वितनोषि मातः शुम्भस्तथाति बलवाननुजो निशुम्भः तौ भ्रातरो तदनुगा निगता तौ च वृत्रं तथा जहि कलं प्रबलं दयार्त्रे मत्तं विमोहय तथा न भवेत् यथासौ त्वं पालयाद्य विपुदानसुरेण मातः छन्दाभिधानतितरां भयविह्वलां च नान्योऽस्ति कोऽपि भुवनेषु सुरार्तिहन्ता यः क्लेशजालमखिलं निदहेत् स्वशक्त्या वृत्रे दया तव यति प्रतिता तथापि जह्ये नमाशु जन दुःखकरं कलं च पापात् समुद्धर भवानि शरैः पुनाना नो चेत् प्रयास्यति तमो ननु दुष्टबुद्धिः ते प्रापिता स्वरवनं विबुधारयो ये हत्वा रणेऽपि विशिखैः किल भावितास्ते त्राता न किं निरयपादभयाद्धयार्द्र यच्छत्रवोऽपि न हि किं विनिहंसि वृत्रं जानीमहे रिपुरसौ तव सेवको न प्रायेण पीडयति न किल पापबुद्धिः यस्तावकस्त्विह भवेदमरानसौ किं त्वत्पादपङ्कजरतान्ननु पीडयेद्वा कुर्मः कथं जननि पूजनमद्यतेऽम्ब पुष्पादिकं तव विनिर्मितमेव यस्मात् मन्त्रावयं च सकलं परशक्तिरूपं तस्मात् भवानि चरणे प्रणतास्मनूनम् धन्यास्ते एव मनुजा हि भजन्ति भक्त्या पादाम्बुजं तव भवाब्धिजलेषु पोत यं योगिनोऽपि मनसा सततं स्मरन्ति मोक्षार्थिनो विगतरागविहारमोहाः ये याज्ञिका सकलवेदविदोऽपि नूनं त्वां संस्मरन्ति सततं किल होमकाले स्वाहां तु तृप्तिजननीमसुरेश्वराणां भूयस्वतां पितृगणस्य च तृप्तिहेतुं मेधासि कान्तिरसि शान्तिरपि प्रसिद्धा बुद्धिस्त्वमेव विशदार्थकरी नराणां सर्वं त्वमेव विभवं भुवनत्रयेऽस्मिन् कृत्वा ददासि भजतां कृपया सदैव व्यासोवाच एवं सुतासुरैर्देवी प्रत्यक्षा सा भवत्तदा चारुरूपधराधन्वी सर्वाभरणभूषिता पाशाङ्कुशवराभीति लसद्बाहुचतुष्टया रणत्किङ्किणिका जाल रसनाबद्धसत्कटिः कलकण्ठीरवाकान्ता क्वणत्कङ्कणनूपुरा चन्द्रकण्ठसमाबद्ध रत्नमौलिविराजिता मन्दस्मितारविन्दास्य नेत्रत्रयविभूषिता पारिजातप्रसूनाच्चल वर्ण समप्रभा रक्तांबर परिधाना रक्तचंदन चर्चिता प्रसाद सुमुखी देवी करुणारस सागरा सर्वशृंगार वेशाढ्या सर्वद्वैतारिणी परा सर्ववेदांत संसिद्धा सच्चिदानंद रूपिणी प्रेणमुस्तां समालोक्य सुरादेवीं पुरस्थितां तानाह
प्रणतानां वा किं वा कार्यं प्रवन्तु मां देवा ऊचुः मोहयैनं रिपुं वृत्रं देवानामपि अतिदुःखदं यथा विश्वसते देवां तथा कुरु विमोहितमायुधे च बलं देहि हतस्याद् येन वा रिपुः व्यासोवाच तथेत्युक्त्वा भगवती तत्रैवान्तरधीयते स्वानि स्वानि निकेतानि जग्मुर्देवामुदान्विताः इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्रयां संहितायां षष्ठस्कन्धे देवी समाराधनाय देवकृतस्तुति वर्णनं नाम पञ्चमोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।